श्रीकुलदेवी सिद्धिकवचं नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तुते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तुते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं
गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा
श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां
गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां
स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता
तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं
कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां
गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत्
कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च
तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं
वन्दे दिव्या मनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्या मनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यं परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्या मनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धा भक्ति समायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या
कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी नमामि कुलदेवीं तां गुह्यशक्तिं सनातनीं भक्ताभीष्टप्रदां देवीं कुलरक्षाविधायिनीं या शक्तिः सर्वभूतानां या श्रीः सर्वगृहेषु च तामाद्यां परमां देवीं वन्दे कुलहितैषिणीं पितृवंशप्रियां देवीं कुलमार्गप्रदर्शिनीं दोषदुःखविनाशाय नमामि करुणामयीं गृहे धर्मे च कार्येषु शुभदां मङ्गलप्रदां स्मृतिमात्रेण कल्याणीं वन्दे सिद्धिप्रदां शिवां गूढरूपां महाशक्तिं कुलपीठनिवासिनीं भक्तभावप्रियां नित्यं वन्दे दिव्यामनस्विनीं या भक्तेषु दया नित्यं या च सौख्यप्रदायिनी सा मे भवतु कल्याणी कुलदेवी शुभप्रदा श्रद्धाभक्तिसमायुक्तैर्ध्याता या हृदि संस्थिता तां वन्दे सिद्धिदां नित्यं कुलसम्पत्प्रवर्धिनीं मङ्गलं या प्रकुर्वीत् कुले नित्यं शुभप्रदा सा देवी मे सदा पूज्या कृपां कुर्यात् सनातनी आद्यशक्तिर्महादेवी कुलदेवी नमोऽस्तु ते प्रसीद परमेशानी भक्तानुग्रहकारिणी श्रीकुलदेवी सिद्धिकवचं कुलदेव्यार्पणमस्तु।